नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पहल्गाम भीकर आक्रमणात् परं बन्धिता भारत पाकिस्तान अट्टारी वागसीमा पुनः प्रवर्तने सज्जीकृता अस्ति। 23 दिनात् परमेव रथ्यायाः प्रवर्तनम् आरम्भं कृतम् अस्ति। अफगानिस्तान राष्ट्रात् शुल्कफलानि गृहीत्वा आगतानि 8 लोरियानानि एव प्रथमवेलायां भारतेषु आगतानि। संघर्षपश्चात्तले 10 लोरियानानि अट्टारीवागसीमायां स्थगितानि सन्ति। भारते इदं प्रथमतया हाइड्रोजन वातके प्रवर्तितमहायानम् उद्घाटयन् अदानी संघः। छत्तीसगढ़ राज्ये खननप्रदेशेषु एव महायानस्य प्रवर्तनमेखला अस्ति। पेट्रोल डीजल वाहनानि विरुध्य हाइड्रोजन वातके प्रवर्तित महायानमेव अदानी संघस्य लक्ष्यम्। 40 टन भारं वोढुं समर्थमिदं यानम् एकवारं 200 किलोमीटर गन्तुं समर्थं च भवति। धन्यवादः।